पठनं कृतवान् छात्रः एव प्रायशः सार्धैकवर्षपूर्वमेव अस्माकं संस्कृतकेन्द्रम् अत्र आरम्भं करणीयम् इति चिन्तनम् आरम्भं कृतवन्तः। इत्युक्ते एतत् उपक्रमः सेण्ट्रल् संस्कृत यूनिवर्सिटी उपक्रमः 2014 तः आरम्भः। प्रतिवर्षं तत्र सेण्ट्रल् संस्कृत यूनिवर्सिटी तः ते पत्रं प्रेषयति सर्वेषाम् IIT IIMs कृते। किन्तु अत्र डीन् आफीस् मध्ये वा डैरेक्टर् आफीस् मध्ये वा रजिस्ट्रार् आफीस् मध्ये वा आगच्छति पत्रं तद् ते पठति वा न पठति अहं न जानामि। तद् ते अवकरकण्ट्रोले स्थापयति। एतदेव केवलम् IIT बाम्बे मध्ये न सर्वेषाम् IIT मध्ये एतदेव भवति। केवलम् IIT कानपुर मध्ये वर्षचतुष्टयपूर्वं ते संस्कृतकेन्द्रस्य आरम्भं कृतवन्तः कोविड् पूर्वमेव। IIT BHU केवलम् IIT द्वयं मध्ये एव पूर्वम् आसीत्। अतः IIT बाम्बे मध्ये करणीयम् इति चिन्तनम् आरब्धम्। अतः गतवर्षे वयं किञ्चित् अधिकम् एतस्य कृते कार्यं कृतवन्तः। तस्मिन् समये प्रोफेसर् अमित अगरवाल महोदयः आसीत् डीन्। तेन सह सम्भाषणम् अभवत्। तस्यापि संस्कृतविषये रुचिः अस्ति। तदनन्तरम् आगतवान् सुदर्शन महोदय, तस्यापि एतस्मिन् विषये रुचिः अस्ति इति दृष्ट्वा महान् आनन्दः। किमर्थमहं वदामि, स्पानिश्, फ्रेञ्च्, जर्मन् एतत् सर्वं संस्कृतमूलतः एव। किन्तु एतेषां भाषाणां कृते तु बहु सर्वेषां रुचिः अस्ति। धनम् अपि दत्त्वा 10,000 धनं दत्त्वा जनाः पठन्ति, किन्तु संस्कृतविषये तादृशं कोऽपि न कुर्वन्ति। किन्तु गतवर्षे वयं अमित अग्रवाल महोदय सह सम्भाषणं कृतवान्, डायरेक्टर् महोदयेन सम्भाषणं कृतवान्। ते सर्वे रुचिं दर्शितवन्तः। तदपि बहु सन्तोषविषयमेव। तदनन्तरं गतवर्षे विश्व संस्कृतदिनमस्ति श्रावणपूर्णिमा दिने आगस्ट् मासे 12 दिनाङ्के। तस्मिन् दिने एव एतस्य संरम्भस्य कार्यक्रमस्य उद्घाटनम् अभवत्। जम्मू कृष्णशास्त्री महोदय संस्कृतपण्डितः एव। सः एव 40 वर्षपूर्वं सः एव संस्कृतसम्भाषणं सर्वे करणीयम् इति चिन्तनं कृत्वा सः जनार्दन हेग्डे महोदय द्वौ मिलित्वा एव संस्कृतसम्भाषणस्य एतस्य आन्दोलनस्य आरम्भं ते कृतवन्तः। महोदय हसति, भवान् तु बहु व्याकरणविषयान् घोषणान् वदति इति। चिन्ता मास्तु, अहं यत् जानामि तदेव वदामि। 40 वर्षपूर्वं संस्कृतं भाषारूपेण सम्भाषणव्यवहाररूपेण वयं कुर्मः इति चिन्तनम्। अतः जम्मू कृष्णशास्त्री महोदयस्य आन्लैन् मार्गेण एव तस्य भाषणं तस्मिन् दिने आसीत्। अहं न जानामि एतस्यां कक्ष्यातः कति जनाः तस्मिन् दिने उद्घाटनदिने आसीत्। गोविन्दः निश्चयेन आसीत् एव। भवान् आसीत् वा? आगस्ट् मासे 12th August 2022 when the inauguration of this happened. तदनन्तरं प्रणवस्य नियुक्तिः अभवत्। अत्र कार्यम् अत्र प्रचलति, बहु सम्यक् रीत्या प्रचलति। आरम्भे 100 जनाः आसन् क्लास् मध्ये, इदानीं तु न्यूनः अभवत्। तद् किमर्थम् एतत् सर्वं वयं चिन्तनं कुर्मः। अत्र पवै मध्ये अपि 2024 डिसेम्बर् पर्यन्तं 1000 जनाः संस्कृतेन वदेयुः इति कार्यक्रमः इदानीं प्रचलति। 1000 जनाः एट् वेरियस् लेवल्स्। केचन महिला भगिनी मधुरा भगिनी अपि एतस्य कार्यक्रमस्य कार्यकर्त्री एव। एतादृशं सा पवै मध्ये एव निवसति। अत्र IIT बाम्बे मध्ये छात्रारूपेण आगत्य पठन्ती अस्ति। एतादृशः बहवः महिलाः जनाः अपि सन्ति पवै मध्ये संस्कृतेन सम्भाषणं कर्तुं पठनम् इदानीं कुर्वन्तः सन्ति। 1000 जनाः वेरियस् लेवल्स् संस्कृतेन वदेयुः। 1000 मुखेषु संस्कृतम् इदानीं कार्यक्रमः प्रचलति अस्ति पवै मध्ये एव। अत्र IIT मध्ये ते अस्माकं कृते एतत् सर्वं व्यवस्थां कृतवन्तः। एतत् सर्वं बहु आनन्दस्य विषयमेव। IIT बाम्बे आरम्भस्य अनन्तरं बहवः IIT मध्ये इदानीं कार्यं प्रचलति। IIT कानपुर मध्ये, IIT कानपुर मध्ये पूर्वमेव, अनन्तरम् IIT इन्दोर् मध्ये, IIT खड़गपुर, बहवः IIT मध्ये इदानीं प्रचलति। नव IITs मध्ये
किन्तु IIT बाम्बे मध्ये किञ्चित् अस्माकं कृते प्रेस्टीजियस् विषयमेव IIT मध्ये वयं यदि संस्कृतं पठामः चेत् अन्य IIT ते दृष्ट्वा तत्रापि एतस्य प्रतिरूपं ते कुर्वन्तः सन्ति सर्वेषां कृते अत्र पठन् सर्वे तु इदानीं द्वितीयकक्षायाः छात्राः इति अहं मन्ये सर्वे इदानीं पठन्तः सन्ति बहु सम्यक् एव अग्रे अपि द्वितीयकक्षानन्तरं तद् केवलं द्वारस्य उद्घाटनमेव अग्रे अपि संस्कृतं पूर्णजीवने पठन्तु इति अहं प्रार्थयामि सर्वेषां कृते धन्यवादः विशेषतया सुदर्शन महोदयस्य कृते सः अत्र आगत्य अस्माकं कृते भाषणं दत्तवान् संस्कृतेनैव लिखित्वा आगतवान् तदपि आनन्दस्य विषयमेव सर्वेषां कृते धन्यवादः विशेषतया नीरज महोदयस्य कृते सः एव पूर्वं गणेश महोदयः एव एतस्य कृते फेसिलिटेशन् कृतवान् तदनन्तरं नीरज महोदय एव अस्माकं कृते एतत् सर्वं कार्यक्रमस्य क्लास् रूम् पिधानं तदनन्तरं तस्य उद्घाटनम् एतत् सर्वं किञ्चित् कष्टमेव IIT मध्ये किन्तु सः सर्वेषां अस्माकं सहायं कृतवान् सर्वेषां कृते धन्यवादः इति उक्त्वा